पदे नमो नमो कृष्णवेदात्मने सत्त्वानां पदे नमः नमः सहमानाय व्यादिने आव्यादिने नाम पदे नमो नमो ककुवाय निषङ्गिने स्तेनानां नमो नमो निषङ्गिने दस्कारां पदे नमो नमो वञ्चते परिवञ्चते स्थायूनां पदे नमः प्रचराय आरण्याणां पदे नमो नमो स्कारिभ्यो स्कारिभ्यो मुष्टनां पदे नमः नमो नमो तन्बाणेभ्यः प्रतिवहानेभ्यः नमो नमो शब्दो नमो नमो श्रेभ्यो नमो नमो आसीनेभ्यः नमो नमो उक्षरेभ्यो स्वाग्रशिष्यो नमो स्वच्छभ्यो ददाभ्यो नमो नमो स्वदाभ्यो नमो नमो श्रेभ्यो अस्वदेभ्यो नमो नमः नमः रुद्राय नमः सर्वाय तपस्पते च नमो नीलग्रीवाय श्रीकण्ठाय च नमः नमः कवर्धनित्यकेशाय च नमः सहस्राशने च नमो मेष्टमाय च नमः नमो अग्निष्टमाय च विषये च नमो अश्वाय च वामनाय च नमो अन्तर्यामनीशेषाय नमो दन्त्याय च दन्तने च नमो अग्र्याय च प्रथमाय च नमो आश्रये च चिराय च नमो नमो शीघ्र्याय च श्रीभ्याय च नमो ऊर्म्याय च सूर्म्याय च नमो च नीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पर्वरजाय च परजाय च नमो मध्यमाय च नमो जगन्याय च बुद्ध्याय च नमो सोत्याय च नमो सोत्याय च चर्याय च नमो याम्याय क्षेम्याय च औरर्याय च कल्याय च नमो श्रुत्याय च वेदान्त्याय च नमो स्वेच्छाय च नमो परिश्रवाय च नमो आशिषे च चिराय च नमो सूराय च विद्यते च नमो वर्धने च वर्धने च नमो दुर्गणे च कवचने च नमो सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दुष्टवे च प्रतिभाय च नमो सूर्याय च नमो शीचे च नेत्रने च नमो सत्याय च सिंदने च नमो सत्याय च पत्याय च नमो कात्याय च नीत्याय च रस्याय च नमो स्वस्त्याय च वेशन्ताय च नमो सत्याय च नमो स्याय च वश्याय च नमो विद्युद्याय च विद्युद्याय च स्वास्थ्याय च वेश्म्याय च नमो वास्तुभ्याय च वास्तुपाय च नमः सोमाय च रुद्राय च चान्द्राय च नमः च बाल्याय च नमः सतनाय चौतनाय च चतुर्थाभ्याय च नमः शिष्याय च बच्छाय च नमः शिल्प्याय च पुलस्त्याय च नमो न्याय च बुद्ध्याय च नमः सुचिलाय च क्षयनाय च नमो उत्तेय च पुलस्त्याय च नमो गोष्याय च विष्याय च नमो संध्याय च विष्याय च नमो देव्याय च विष्याय च नमो वसुंध्याय च विष्याय च नमो चित्याय च वित्याय च नमो सूर्याय च रोप्याय च नमो सूर्याय च विष्याय च नमो सूर्याय च सत्याय च नमो कृष्णाय च विद्यते च हृदेभ्यो देवानागं द्वेभ्यो नमः चिन्केभ्यो नमः चिन्केभ्यो नमः आवत्येभ्यो चिन्केभ्यः द्रावे अन्तरिष्पदे दरिद्रं नीलो यथा येषां पुरुषाणां येषां पशूनां वेद्मा रोमो येषां किञ्चनावदो याते रुद्रस्वाहवेशजे शिवारुद्रशवेशजे दयमोदृशे हिमाकुर्दिने क्षेत्रं तमसमुद्रं दयानो विश्वासदर्शनते अर्जुनयो मानो महान्तं मानो अपगमानो जुच्छुदमुषुमश्रम मानो प्रियचेद्योतवात्रं दयानं सुदेव जीषा मानसवेन वशमानो वशमानो अश्वेश्वरेशा वीरान्मानो अश्वेधर्षन्त्यं शान्ते आरात्रे स्वब्दस्मस्ते अस्तो रक्षा करोद्योद्योद्योद्याः विश्वामित्रं दयानुष्यन्तेनाः परमेश्वरादित्युदेशिवाद्यस्यायोः अवस्या सुनाय मेदुष्माय सुना भवा परमेश्वरादित्यं सुनाते विकीर्तनो स्मृते स्मृतिः यास्ते सहस्रो दिव्यद्यास्तिधाः
असाय सहस्रदीयः असमीसान बहुप्रातराक्ताङ्कुते सहस्राणि सहस्रयुक्तज भूम्या एषाकं सहस्रे द्विमध्यसे अस्मिन् द्वाया दण्डे चेद्वादि नीलग्रीवास्घण्टाः सर्वासु स्थिताः नीलग्रीवासु ऋतुस्थिताः लोहिताः एवं तेन